श्री नवग्रह कवचम्। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं सर्वगणागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं सर्वगणागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदिति नन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं स्तेयं सर्वगणागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदिति नन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं स्तेयं सर्वगणागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदिति नन्दनः। पादौ केतुः सदा पातु। वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं स्तेयं सर्वगणागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेऽदितिनन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं स्तेयं सर्वगणागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेऽदितिनन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं सर्वङ्गनागमः। सर्वपापः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं सर्वङ्गनागमः। सर्वपापः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु। भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं सर्वङ्गनागमः। सर्वपापः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं सर्वङ्गनागमः। सर्वपापः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मेदितिनन्दनः। पादौ केतुः सदा पातु वाराहा सर्वाङ्गमेव च। तिथयोष्टौ दिशः पातु नक्षत्राणि वपुः सदा। अंशौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पातु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधिः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं सर्वङ्गनागमः। सर्वपापः प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्या च या भवेत्। बह्वपत्या जीववत्सा कवचस्य प्रसादतः। इति श्री ग्रहयामले उत्तरखण्डे नवग्रहकवचम्। श्री नवग्रहार्पणमस्तु। ॐ श्री नवग्रहदेवताभ्यो नमः।